अथ 95तमः सर्गः। अथ शैलाद्विनिष्क्रम्य मैथिलीम् कोसलेश्वरः अदर्शयच्छुभजलाम् रम्याम् मन्दाकिनीम् नदीम् अब्रवीच्च वरारोहाम् चन्द्रचारुनिभाननाम् विदेहराजस्य सुताम् रामो राजीवलोचनः विचित्रपुलिनाम् रम्याम् हंससारससेविताम् कुसुमैरुपसम्पन्नाम् पश्य मन्दाकिनीम् नदीम् नानाविधैस्तीररुहैर्वृताम् पुष्पफलद्रुमैः राजन्तीम् राजराजस्य नलिनीमिव सर्वतः मृगयूथनिपीतानि कलुषाम्भांसि साम्प्रतम् तीर्थानि रमणीयानि रतिम् सञ्जनयन्ति मे जटाजिनधराः काले वल्कलोत्तरवाससः ऋषयस्त्ववगाहन्ते नदीम् मन्दाकिनीम् प्रिये आदित्यमुपतिष्ठन्ते नियमादूर्ध्वबाहवः एते परे विशालाक्षि मुनयः संशितव्रताः मारुतोद्धूतशिखरैः प्रमृत्त इव पर्वतः पादपैः पुष्पपत्राणि सृजद्भिरभितो नदीम् क्वचिन्मणिनिकाशोदाम् क्वचित् पुलिनशालिनीम् क्वचित् सिद्धजनाकीर्णाम् पश्य मन्दाकिनीम् नदीम् निर्धूतान् वायुना पश्य विततान् पुष्पसञ्चयान् पोप्लूयमानानपरान् पश्य त्वम् तनुमध्यमे पश्यैतद्वल्गुवचसो रथाङ्गाह्वयनाद्विजाः अधिरोहन्ति कल्याणि निष्कूजन्तः शुभागिरः दर्शनम् चित्रकूटस्य मन्दाकिन्याश्च शोभने अधिकम् पुरवासाच्च मन्ये तव च दर्शनात् विधूतकल्मषैः सिद्धैस्तपोदमशमान्वितैः नित्यविक्षोभितजलाम् विगाहस्व मया सह सखीवच्च विगाहस्व सीते मन्दाकिनीम् नदीम् कमलान्यवमज्जन्ती पुष्कराणि च भामिनी त्वम् पौरजनवद्व्यालानयोध्यामिव पर्वतम् मन्यस्व वनिते नित्यम् सरयूवदिमाम् नदीम् लक्ष्मणश्चैव धर्मात्मा मन्निदेशे व्यवस्थितः त्वम् चानुकूला वैदेहि प्रीतिम् जनयति मम उपस्पृशंस्त्रिश्रवणम् मधुमूलफलाशनः नायोध्यायै न राज्याय स्पृहये च त्वया सह इमाम् हिरम्याम् गजयूथलोडिताम् निपीततोयाम् गजसिंहवानरैः सुपुष्पिताम् पुष्पभरैरलङ्कृताम् न सोऽस्ति यस्यान्न गतक्लमः सुखी इतीव रामो बहुसङ्गतम् वचः प्रिया सहायः सरितम् प्रतिब्रुवन् चचाररम्यम् नयनाञ्जनप्रभम् सचित्रकूटम् रघुवंशवर्धनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 95तमः सर्गः।